ओम नमः शिवाय। ओम यज्ञोपवीतं परमं पवित्रं प्रजापते सहजं पुरस्ताद आयुष्यमध्यं प्रियवञ्चदुभ्रं यज्ञोपवीतं परमस्तु तेजः यज्ञोपवीतधारण शुभ मुहूर्तो अस्तु सुप्रतिष्ठितमस्तु। ओम विष्णु परमं पदकं सदा पश्यन्ति सूरयः दिवि वचक्षुरादतं तद्विप्रासो विपन्यमोदां ध्रुवागं विष्णुविन्दते विष्णोर्यत्परमं पदम्। భక్తులంతా నిద్రావస్థలో ఉన్నట్టున్నారు. ఒకసారి గట్టిగా కైలాసానికి వినబడాల. ఓం నమః శివాయ. ఓం నమః ఆయుష్ేంద్రియే ప్రతిష్ఠతే శ్రీ మహాగణాధిపతి సంపూర్ణ అనుగ్రహ ప్రసాద సిద్ధిరస్తు. चंद्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह कुङ्कुमादिपरमद्रव्याणि समर्पयामि सर्वोपचारार्थमक्षतां समर्पयामि अथ पुष्पैः पूजयामि। ओम सुमुखाय नमः, ओम कपिलाय नमः, ओम एकदन्ताय नमः, ओम गजकर्णिकाय नमः, ओम लम्बोदराय नमः, ओम विकटाय नमः, ओम विघ्नराजाय नमः, ओम धूमकेतवे नमः, ओम गणाध्यक्षाय नमः, ओम बालचंद्राय नमः, ओम मुक्तयक्षयाय जन्मदा आपो जनयधा जनः। अनंतर शुद्ध आचमनीयं समर्पयामि वस्त्रयुग्मं समर्पयामि। ओम युवासुवासा परवीदागाश्रवश्रेयान् पवतिजायमानः तन्देराजकवयवन्नयन्ति स्वादियो मनसा देवयन्तः वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं समर्पयामि। ओम श्रीमन्महागणाधिपतये नमो नमः। ध्यायामि ध्यानम् ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात्। ध्यायामि ध्यानं समर्पयामि आवाहयामि सुवर्णखचितहेमसिंहासनं समर्पयामि हस्तारविन्दयोः अर्घ्यं समर्पयामि। भजन्द्रैर्वाद्यम् ओम भूर्भुवस्वः महागणपतिमावाहयामि स्थापयामि पूजयामि नामवस्त्रवस्त्रमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत स्वन्वन्नो दिवस्येधसादरम्। ओम श्रीमन्महागणाधिपतये नमः। ध्यायामि ध्यानमावाहयामि ध्यानं समर्पयामि।